नारायणं पद्मभवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपादं महान्तं गोविन्दयोगीन्द्रम् अतस्य शिष्यं श्रीशङ्कराचार्यमतस्य पद्मपदं च हस्तामलकं च शिष्यं तं तोटकं वर्तिककारमन्यन् अस्मद्गुरून् सन्ततमानतोऽस्मि। हंसाभ्यां परिवृत्तहार्दकमले शुद्धे जगत्कारणौ विश्वाकारमनेकदेहनिलयं स्वच्छन्दमानन्दकं सर्वाकारमखण्डचिद्गणरसं पूर्णं ह्यनन्तं शुभं प्रत्यक्षाक्षरविग्रहं गुरुवरं ध्यायेद्विभुं शाश्वतम्। नमामि सद्गुरुं शान्तं प्रत्यक्षशिवरूपिणं शिरसा योगपीठस्थं मुक्तिकाम्यार्थसिद्धये प्रातः शिरसि शुक्लाब्जे द्विनेत्रं द्विभुजं गुरुं वराभयकरं शान्तं स्मरेत् तन्नामपूर्वकम् प्रसन्नवदनाम्भोजं सर्वदेवस्वरूपिणं तत्पादोदकजां धारां निपतन्तीं स्वमूर्धनि तया संक्षालयेद् बाह्यम् आन्तरं दैहिकं मलं तत्क्षणाद्विरजो मर्त्यो जायते स्फटिकोपमः तीर्थानि दक्षिणे पादे वेदास्तन्मुखमाश्रिताः पीयूषभाजनं हंहो सद्गुरो करनेत्रयोः आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्ना प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। ऋषय ऊचुः गुह्याद् गुह्यतरा सारा गुरुगीता विशेषतः तव प्रसादात् श्रोतव्या तां सर्वां ब्रूहि सूतनः। सूत उवाच कैलासशिखरे रम्ये भक्तानुग्रहतत्परं प्रणम्य पार्वती भक्त्या शङ्करं परिपृच्छति। पार्वत्युवाच नमस्ते देवदेवेश परात्पर जगद्गुरो सदाशिव महादेव गुरुदीक्षां प्रयच्छ मे। भगवन् सर्वधर्मज्ञ व्रतानामुत्तमोत्तमं ब्रूहि मे कृपया शम्भो गुरुमाहात्म्यमद्भुतम्। केन मार्गेण भूस्वामिन् देहि ब्रह्ममयो भवेत् कुरु मे अनुग्रहं देव नमामि चरणौ तव। ईश्वर उवाच मम रूपासि देवी त्वं त्वद्भक्त्या तद्वदाम्यहं। लोकोपकारक प्रश्नः कृतः केनापि नो पुरा। यो गुरुः स शिवः प्रोक्तो यः शिवः स गुरुस्मृतः विकल्पं यस्तु कुर्वीत स भवेत् पातकी गुरो। दुर्लभं त्रिषु लोकेषु तच्छृणु प्रवदाम्यहम्। गुरुं ब्रह्मा विना नान्यत्
సత్యం సత్యం వరాననే వేదశాస్త్రపురాణాని చ ఇతిహాసాదికాని చ మంత్రతంత్రాదివిద్యాశ్చ స్మృతిరుచ్చాటనాదికం శైవశాక్తాగమాదీని హ్యన్యే చ బహవో మతాః భ్రామకా సర్వ ఏవైతే జీవినామల్పచేతసాం.